नवमं दशकम् स्थितः स कमलोद्भवस्तव हिनाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननश्चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजा महार्णवविघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् कयेशकमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयस्स खलु नाल रन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् ततः प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरे प्रबोधविशदीकृत सकलु पद्मिनीसम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशाव्यशिष्टपरितुष्टधीर्भुजगभोगभागाश्रयं किरीटमकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताबरम् कलाय कुसुमप्रभं गलतलोलसत्कौस्तुभम् वपुस्तयि भावये कमल जन्मने दर्शित श्रुति प्रकर दर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदषिदिष्ट दृशोधु मे भुवन निर्मित कर्मठा मिति वर्णित स्वगुण पा मा लभस्व भुवनत्रयैरचनदक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवद्वकिल साधनी मयि च संवेदसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरा नवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किलकम् पयसि पङ्कजं वायुना भवद्बलविजृम्भितपवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव प्रकल्प्य भुवनत्रये प्रववृते तथा निर्मितौ तथाविधकृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मा गुरुदयोक्षितैरीक्षितैः